शुषारथिरश्वानि वयन्मनुष्यान्ने नीयते अभिषुभिर्वाजिन इव हृत्प्रतिष्ठम् यदजिरम् जविष्टम् तन्मे मनः शिवसङ्कल्पमस्तु हेतुम् न स्तोषम् महोधर्माणम् तविषीम् यस्य स्त्रितो व्योयसा वृत्रम् विपर्वमर्दयात् अन्विरनुमते त्वम् मन्यासैषञ्जनस्कृधे श्रत्वे दक्षाय नो हिनु प्रण आयुङ्गुसितारिषः अनुनो अद्यानुमतिर्यज्ञम् देवेषु मन्यताम् अग्निश्चाव्यवाहनो भवतम् दातु सेमयः श्रीवारिपृदुश्चुपेया देवानामधित्वता युषस्वहव्यमाहुतम् व्रजाम् देवी विद्धिनः क्षमामण्डले भूपभूपालवृन्दैः सदा सेवितं यस्य पादारविन्दं मनश्चैन लग्नं गुरुरङ्घ्रिपद्मे ततः किं